पुष्कृतेन्त्वा साधयामि मल्मलाभवतीन्त्वा साधयामि ज्वलतीन्त्वा साधयामि। ओम श्री गुरुभ्यो नमः। हरिः ओम। श्री महागणाधिपतये नमः। ओम श्री महासरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम श्री महासरस्वत्यै नमः। देवीं वाचं जनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सानो मन्त्रेशमूर्जं दुहानां धेनुर्वागस्मान् प्रसुष्टदयितो अयं मुहूर्तस्य मुहूर्त अस्तु। सुमुहूर्तकाले सूर्यादीनां द्वारां ग्रहाणामत्यन्ता अनुकूल्यता फलसिद्धिरस्तु। यशो नाम रूपाभ्यां या देवी सर्वमङ्गलाः दयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं। शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदैतेन्द्रियं स्मरामि। यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्भुजयोद्भूते त्रिबाणे तिर्मतिर्ममः स्मृते सकलकल्याणभाजनं यत्र यायते पुरुषस्तव जन्नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः नाभस्तेषां यस्तेषां कृतस्तेषां पराभवः येषां देवरस्यावो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदः लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्येष्वे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः। ओम आचम्या केशवाय नमः। अच्युताय नमः। अनन्ताय नमः। गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। ओम भूः ओम भवः ओम शिवः ओम महाञ्जनः ओम तपः ओम सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम ज्योतिरसमृतं ब्रह्मोद्भवस्वरो मम उपात्त समस्त दुरित क्षयद्वार श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीय परार्धे श्वेत वराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमे पादे क्रौञ्चक द्वीपे रमणक वर्षे ऐन्द्रिक खंडे राखी मखिनी पर्वत मध्ये समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमानेन व्यवहारिक चान्द्रमानेन प्रभवादि षष्ठी संवत्सराण मध्ये कर नाम संवत्सरे उत्तरायणे शिशिर ऋतु माघमासे फाल्गुणमासे शुक्लपक्षे दशम्यां एकादश्यां वासरः शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विशेषण विशिष्टाय शुभतिथो श्रीमान् श्रीमतः कौंडिन्यगोत्रोद्भवस्य बालसुब्रह्मण्य नामधेयस्य नक्षत्र भरणी नक्षत्र जातायाः मम नूतन गृह स्थल भूभाण्ड सिद्ध्यर्थं शान्त्यर्थं मम नूतन गृह स्थल भूभाण्ड सिद्ध्यर्थं वास्तु पूजा अद्य करिष्ये। ओम तदंग कलशाराधनं कलशे कलशे गन्धपुष्पाक्षतैर्भ्यश्च गंगे चुमने च वा गोदावरी सरस्वती नर्मदेशुन्द काव्रियो जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेण्याजगोतमे भागीरथी च विख्याता पञ्चगङ्गा प्रकीर्तात् मम तीर्थक्षेकारकाः पूजा द्रव्याणि संप्रोक्ष இந்த வெத்தலையை प्रोक्षण பண்ணுங்க எல்லாமே எல்லா ஃப்ரூட்ஸ் ओम पूजा द्रव्याणि संप्रोक्ष देवं அந்த गणपति மேல आत्मानं च संप्रोक्ष உங்க மேல आत्मानं च संप्रोक्षाः अमृतैः प्राणनविधास्तान् पक्वयते। ओम शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये।
वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा श्री महागणपति देवता यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्न खचित सिंहासनं समर्पयामि पादयोः पाद्यं हस्तयोः अर्घ्यं उपचारक स्नानं आपो हिष्टाम यो भवः तान ऊर्जे दधातन महेरणाय चक्षुषे यो वः शिवतमो रसः तस्य भाजय तेहनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथ जनः ॐ श्री महागणपति देवता भ्यो नमः गन्धान्धारयामि चंदन हंगे वेच्चिट्टुन्नु कुंकुमविलेपनं समर्पयामि अर्चना पंडित ओम शुमुखाय नमः ओम एकदंताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम सर्वसिद्धि प्रदायकाय नमः ओम कुमारगुरवे नमः ओम विनायकाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम गौरीपुत्राय नमः ओम गणेश्वराय नमः ओम स्कंदाग्रजाय नमः ओम अव्ययाय नमः ओम हरये नमः ओम श्री महागणपति देवता भ्यो नमः नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि धूपमाग्रापयामि वनस्पत्यर्थवेद्ये नानागन्धैर्सुसंयुतम् आग्रह्य सर्वदेवानां धूपोऽयं प्रतिगृह्यतः धूपमाग्रापयामि వెత్తలే ప్రోక్షణ పంటను మేడం ఓం గురుభ్యవశ్వః ఇంద ఫ్రూట్స్ ओम गुरुभ्यश्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन परिषिञ्जामि अमृतमस्तमृतास्तृण्वसि ओम श्री महागणपति देवताभ्यो नमः ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये उदकपानीयं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि అన్ని మీట్లో ఉన్నట్టుంది మీరేనా అది గంట చూసి గుర్తుపెట్టారు నీరాజనం దధాతే ఓం ఓం వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా శ్రీ మహాగణాధిపతి దేవతాయే నమః ఆనందకర్పూర నీరాజనాంతం శుద్ధ ఆచమనీయం సమర్పయామి సంతత శ్రీరస్తు సంతసమంగళాని భవంతు నిత్యశ్రీరస్తు నిత్యమంగళాని భవంతు హర నమః పార్వతీపతే హర హర మహాదేవ जय गणेश भगवान की जय हर नमः पार्वतीपते हर हर महादेव ओम ओम सुमुखश्चेकदन्तश्चाकपिलो गजकन्निकः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हिरण्यस्कन्धपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि ऐन्द्रङ्गो प्रदक्षिणपण्डिते नहीं नहीं बजेगा इतना छोटा सा यानि कानि च पापानि जन्मा मून यानि कानि च पापानि जन्मान्तरः कृतानि च तानि तानि प्रदर्शन्ते प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवा शरणागतवत्सलः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष
गणाधिप आत्मप्रदक्षिणमस्कारां समर्पयामि पुनः पूजां च करिष्ये चत्रयामरात् सर्वोपचारपूजां समर्पयामि सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा श्री महागणाधिपति देवतानुग्रहता सिद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु हर नमः पार्वतीपतये हर हर महादेव ओम ततः आदित्याय नमः ग्रहदेवताभ्यो नमः आकृष्टेन सावर्तमानो निवेशयन् अमृतमच्चन् च हिरण्येन सवितार्थेन देवोय आदिभवनान् पश्चन्नो अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य श्रुतं तद्रुद्राय प्रचेतसे मेधस्तमाय तप्यसे होचे वशन्तमकं हृदये यमानस्य अधिदेवता प्रत्यदि देवता सहित सूर्यग्रह सहित वास्तुपुरुष देवता स्थापयामि पूजयामि